नमस्काराः मित्राणि। सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गते अदादिप्रकरणपाठे भवतां समेषां स्वागतम् अस्ति। अद्य 25-अधिक-200तमः पाठः प्रारभ्यते। विगते पाठे द्विष अप्रीतौ इति धातोः लट्लकारम् आरभ्य आशीर्लिङ्लकारपर्यन्तं लकाराणां रूपाणि यथास्थानं साधयित्वा विशेषप्रक्रिया निर्देशपूर्वकं निगदितानि। लुङः लृङश्च द्वयोः लकारयोः रूपाणि निगदितुम् अवशिष्टानि तानि उच्यन्ते। ततः अग्रे दुह प्रपूरणे इति धातुः अस्ति, तस्य धातोरपि रूपाणि वक्ष्यन्ते। प्रथमं द्विषधातोः लुङि-लकारे रूपम् उच्यते। जानन्ति भवन्तः द्विषधातुः अनिट् वर्तते, इगुपधः वर्तते, उपधायाम् इकारः अस्ति, क्षलन्तश्च वर्तते। अतः अस्मात् धातोर्विहितस्य लुङि चिलेः स्थाने प्राप्तं चिलेः सिच् इति सिजादेशं बाधित्वा कसादेशो भवति। सूत्रमस्ति शल इगुपधादनिटः कसः। अनेन सूत्रेण चिलेः स्थाने कसादेशे अनुबन्धलोपे तत्र अकारान्तं स इति रूपम् अवशिष्यते। ककारस्य संज्ञा भवति, लोपो भवति। अयम् आदेशः कित् वर्तते। कित्वात् तस्मिन् परे धातोः उपधायाः प्राप्तस्य गुणस्य किङिति च इति निषेधो भवति। एकं रूपं साधनीयं। द्विषधातोः लुङि अडागमे लुङः स्थाने तिवादेशे अद्विषति चिलि लुङि इति चिलौ चिलेः सिच् इति सिजादेशः प्राप्तः। तं बाधित्वा शल इगुपधादनिटः कसः इति सूत्रेण चिलेः स्थाने कसादेशो भवति। अनुबन्धलोपे स इति अवशिष्यते। किं रूपं जातम्? अद्विषसति। द्विषः उपधायाः इकारस्य गुणः प्राप्तः पुगन्तलघुपधस्य च इति कसस्य कित्वात् किङिति च इति गुणनिषेधो जातः। गुणनिषेधे अद्विषसति इत्यत्र धातोः षकारस्य कस प्रत्ययावयव सकारे परतः षढोः कहसि इति सूत्रेण ककारादेशो भवति। मूर्धन्यः यः षकारः धात्ववयवः तस्य स्थाने ककारादेशः। ककारात् परस्य स प्रत्ययावयव सकारस्य षत्वं भवति। आदेशप्रत्यययोः कषयोगे क्ष इति रूपं जायते। तेः इकारस्य लोपो भवति इतश्च। तेन किं रूपं जातम्? अद्विक्षत्। एवमेव अन्येषु अपि प्रत्ययेषु अद्विक्षत्, अद्विक्षताम्, अद्विक्षन्, अद्विक्षः, अद्विक्षतम्, अद्विक्षत, अद्विक्षम्, अद्विक्षाव, अद्विक्षामा। तत् एकं रूपं लिखितं वर्तते ग्रन्थे अद्विक्षत् इति। अन्यानि रूपाणि स्वयं ऊहनीयानि। एवमेव आत्मनेपदे अपि। आत्मनेपदे अपि चिलेः स्थाने कसादेशो भवति। कसस्य कित्वात् गुणनिषेधो भवति। धातोः षकारस्य कत्वं भवति। ककारात् परस्य प्रत्ययावयव सकारस्य मूर्धन्यादेशो भवति। कषयोगे क्ष इति रूपं जायते। तत्र प्रथमपुरुषैकवचने रूपं भवति अद्विक्षत। द्विवचने अद्विक्ष आताम् इत्यत्र आतामः आकारस्य आतोङ्गितः इत्यनेन इ आदेशः
प्राप्तो भवति तं बाधित्वा सप्रत्ययावयवस्य अकारस्य लोपः क्रियते। केन सूत्रेण? सप्रत्ययावयव लोपार्थं सूत्रमस्ति, स्मर्यते न? पूर्वं पठितम् अस्ति। कसस्याचि कसस्याचि इति सूत्रेण अजादौ प्रत्यये परतः अजादौ तङि परतः किं भवति? कस प्रत्ययावयवस्य अन्त्यसकारस्य लोपो भवति। तो आकार लोपे जाते अतः परत्वाभावात् आकारस्य इ आदेशो न भवति। आकारात् परस्य आकारस्य ङितः आकारस्य इ भवति। आतो ङितः इति सूत्रेण अतः परस्य ङिताम् आकारस्य इ स्यात् इति सूत्रार्थः। यदा इ आदेशं बाधित्वा आकार लोपो जाता है तदा अकारात् परत्वाभावात् इ आदेशो न भवति। वर्ण सम्मेलने रूपम जायते किम? अद्विक्षाताम्। बहुवचने झ प्रत्यये अद्विक्ष झ। अत्र यावत् झ अस्ति तावत् अजादित्वाभावात् अकार लोपो न भवति। अकार लोपाभावे अतः परत्वम् अस्ति झस्य, अतः आत्मने पदे श्वनतः इति सूत्रं न प्रवर्तते। झस्य अदादेशो न भवति। कुतः? अदादेशो भवति अनकारात् परस्य, अकार भिन्नात् वर्णात् परस्य। अत्र तु अकारात् परः झ अस्ति, अतः अदादेशाभावे झोन्तः इति झस्य अन्तादेशो भवति। अन्तादेशे कृते अद्विक्ष अन्त। अब इदानीम अन्त इति अजादिः तंग जातः, तस्मिन् परे अकारस्य लोपो भवितुम् अर्हति। लोपो वा क्रियताम् अतो गुणे इति पररूपं वा उभयथापि प्रक्रिया वर्तते। अकार लोपे कृते सम्मेलने किं रूपं जातम्? अद्विक्षन्त। एवं च आत्मने पदे लुङि लकारे रूपाणि भवन्ति। अद्विक्षत, अद्विक्षाताम्, अद्विक्षन्त, अद्विक्षथाः, अद्विक्षाथाम्, अद्विक्षध्वम्, अद्विक्षि, अद्विक्षावहि, अद्विक्षामहि। अद्विक्षि इत्यत्रापि इति परतः इट् अजादिः तङ् वर्तते, तस्मिन् परे अकारस्य लोपो भवति। यदि अल्लोपो न स्यात् तर्हि अकार्यकारयोः गुणः स्यात्। अकार लोपेन रूपे भेदो जायते। कुत्र? प्रथम पुरुष द्विवचने, मध्यम पुरुष द्विवचने, उत्तम पुरुषैक वचने च। अन्यथा आतामः आकारस्य इ आदेशः स्यात्। रूपाणि जातानि लुङि लकारे द्वयोरपि पदयोः। इदानीं लृङि लकारे यथा लृटि भवति तद्वत् स्य प्रत्यये परे धातोः उपधायाः इकारस्य गुणो भवति। अन्या प्रक्रिया सैव वर्तते। शकारस्य षडोकस्य इति कत्वं ककारात् परस्य स्य प्रत्ययावयव सकारस्य मूर्धन्यादेशः कषयोः योगे क्ष इति रूपं। रूपाणि भवन्ति परस्मैपदे अद्वेक्ष्यत्, अद्वेक्ष्यताम्, अद्वेक्ष्यन्, अद्वेक्ष्यः, अद्वेक्ष्यतम्, अद्वेक्ष्यत, अद्वेक्ष्यम्, अद्वेक्ष्याव, अद्वेक्ष्यामान्। आत्मनेपदे अद्वेक्ष्यत, अद्वेक्ष्येताम् अत्र भवति। आतामः आकारस्य इ आदेशः, अतः अद्वेक्ष्येताम् इति भवति। अकारात् परः अस्ति ङितः आकारः, तस्य इ आदेशे गुणे रूपं भवति अद्वेक्ष्येताम्, अद्वेक्ष्यन्त, अद्वेक्ष्यथाः, अद्वेक्ष्येथम्, अद्वेक्ष्यध्वम्, अद्वेक्ष्ये, अद्वेक्ष्यावहि, अद्वेक्ष्यामहि। एवं च दुषधातोः सर्वेषु लकारेषु रूपाणि उक्तानि। अग्रे धातुः अस्ति दुह प्रपूरणे।
प्रपूरणे अर्थे अयं धातुः वर्तते। किं भवति प्रपूरणं? प्रकर्षेण पूरणम् इति न, प्रपूरणम् इत्यस्य अत्र अर्थः विशेषः। पूर्णम् आप्यायनं, तस्य पूरणस्य अभावः प्रपूरणम्। अत्र प्र इति उपसर्गबलेन धात्वर्थः विपरीतो जायते। पूर्णाभावः किं भवति? गवादीनाम् ऊधसि दुग्धं पूरितं भवति। तस्य दोहनेन ऊधसि स्थितं दुग्धं पात्रे आगच्छति। एवं प्रकारेण दोहनेन पात्रं पूरितं भवति। ऊधः दुग्ध विरहितं जायते, लघु जायते, मृदु जायते। यावत् पर्यन्तम् ऊधसि दुग्धं पूरितं भवति तावत् ऊधः कठोरं भवति, दुग्धेन परिपूर्णं भवति। यदा दुग्धा गोपालः ऊधशः दुग्धं क्षारयति, निस्सारयति, तदा तद्दुग्धं पात्रे आगच्छति। ऊधश्च दुग्धविरहितं जायते। दुग्धक्षारणे अर्थे ऊधसः सकाशात् दुग्धनिष्कासने अर्थे अत्र अयं धातुः वर्तते। उदाहरणं पठितम् अकथितं च इति सूत्रे गां दोग्धि पयः। द्विकर्मकोऽयं धातुः दुह्याच पच दण्ड रुधि प्रच्छी ची ब्रू शाशु जीमथ मुषाम कर्मयुक्ष्याद कथितम तथा स्यान्निह्रि कृष्वहाम। अकथितं च इति सूत्रेण अपादानादि विशेषैः अविवक्षितस्य कारकस्य कर्मसंज्ञा जायते। तेन गोः अपि कर्मत्वम् अत्र वर्तते। कर्मणि द्वितीया गां दोग्धि पयः। पयः इत्यपि कर्म, एकं मुख्यं कर्म अपरं गौणं कर्म। तेन दुः धातुः अकर्मकः। दुहादयः षोडश धातवः सन्ति, ये द्विकर्मकाः सन्ति। अस्य धातोः रूपाणि वक्तव्यानि। काचित् क्वचित् प्रक्रिया अपि वक्तव्या। दुह धातोः लटि, लटः स्थाने तिपि, शपि, शपो लुकि, दुहति। टिपि शिपि मिपि च परे धातोः उपधायाः गुणो भवति। पुगन्त लघु पदस्य च उकारस्य गुणः ओकारः। दोह ति हकारस्य धात्ववयवस्य हकारस्य होढः इति सूत्रेण प्राप्तं ढत्वं बाधित्वा दादेर्धातोर्घः दकारादिरयं धातुः। तस्मात् कारणात् ढत्वं बाधित्वा घकारादेशो भवति। हकारस्य घकारः। तर्हि किं रूपं जातं? दोघ ति। घकारात् परः तकारः अस्ति, घकारः अस्ति झष्। झषः परस्य तकारस्य थकारस्य च स्थाने धकारादेशो भवति। किमस्ति सूत्रं? झषस्तथोर्धोधः। तेन घकारात् झषः परस्य तेह तकारस्य धकारो भवति। तर्हि किं रूपं जातं? दोघ धी। धकारे परे घकारस्य झलां जश् झषि इति जस्त्वं। घकारस्य जस्त्वं गकारः। रूपं सिद्धं दोग्धि। द्विवचने तसः ङित्वात् गुणो न भवति, गुणनिषेधो जायते। तर्हि दुः तस् असैव प्रक्रिया। हकारस्य घत्वं, घकारात् परस्य तकारस्य धत्वं, घकारस्य जस्त्वं। किं रूपं जातं? दुग्धस्। ऋत्वे विसर्गे दुग्धः, दुग्धः। पयः वाची दुग्ध शब्दः पुल्लिङ्गो नास्ति। दुग्धः इति तिङन्तं पदं। सुबन्तं तु दुग्धं भवति। दुग्धं दुग्धः इति वाक्यं यदा भवति
तदा अर्थः कः भविष्यति? दुग्धं दुग्धः। कः अर्थः? एतौ गोपौ दुग्धं दुग्धः। दोहनकर्तारौ द्वौ पुरुषौ स्तः अथवा द्वे स्त्रिये स्तः। एते गोपिके दुग्धं दुग्धः। दुग्धः इति तिङन्तं क्रियावाचकं पदम्, कर्म वर्तते दुग्धं। दोग्धि दुग्धः बहुवचने झेह अन्तादेशे दुहन्ति। तत्र घत्वादि प्रक्रिया नास्ति। दादेर्धातोर्घः इत्यनेन हकारस्य घकारो भवति कुत्र? झलि पदान्ते च। अत्र पदान्तत्वम् अपि नास्ति हकारस्य, झल अपि परो नास्ति, अकारः परः अस्ति। अतः दुह्वन्ति सम्मेलने दुहन्ति इति रूपम्। मध्यम पुरुषैकवचने सीपी प्रत्यये सीपी परे धातोः उपधायाः गुणो भवति। दोह सी हकारस्य घकारः दोघ सी। अत्र सी प्रत्यये सकारः अस्ति, तस्मिन् सकारे परे दोघ इत्यत्र धात्ववयवस्य दकारस्य भष भावो भवति। से परे द्वे परे च एकाचो बशो भष झषन्तस्य द्वोः। झषन्तं रूपं वर्तते। धातुः दुः, तदवयवः एकाच अपि व्यपदेश भावेन दुः एव। तस्य अवयवः बश कः? बकारः। झषन्तोऽयं धातुः जातः हकारस्य घत्वे कृते दोघ इत्यत्र झषन्तत्वं धातोः अस्ति। तदवयवः बश अस्ति दकारः। तस्य दकारस्य स्थाने भष भवति चतुर्थः। दकारस्य स्थाने धकारो भवति। बश अस्ति तृतीयः, भष अस्ति चतुर्थः। ब ग ड द एते चत्वारः वर्ग तृतीयाः च वर्गं विहाय चत्वारः वर्णाः सन्ति। तेषां स्थाने चतुर्थवर्णाः आदेशाः भवन्ति भषभावेन। भ घ ढ ध एते आदेशाः। दकारस्य धकारः भषभावे कृते कस्मिन् परे? सकारे परे। कुत्र वर्तते सकारः? सी इत्यत्र सकारः। अन्यत्र सकारः नासीत्। प्रथम पुरुषे त्रिषु रूपेषु दोग्धि दुग्धः दुहन्ति, तत्र सकारः परः नासीत्। ध्व शब्दः वा परो नासीत्, पदान्तत्वं वा नासीत्। अतः तत्र न जातः भषभावः। अत्र सकारः परः अस्ति। मध्यम पुरुष बहुवचने द्वे प्रत्यये ध्व शब्दः परो भविष्यति, तत्रापि भषभावो भविष्यति। भषभावे कृते दकारस्य स्थाने धकारादेशे किं रूपं जातं? धोघ सी। घकारस्य चर्त्वं ककारः, ककारात् परस्य सकारस्य षत्वं कौशयोः योगे क्षकारे किं रूपं जातं? धोक्षी। मध्यम पुरुष द्विवचने थसः थकारस्य धकारादेशो भविष्यति। झषस्तथोर्धोधः इति सूत्रेण तकारस्यापि धकारो भवति, थकारस्यापि धकारो भवति। तो यथा प्रथम पुरुष द्विवचने तसि रूपं दुग्धः, तथैव मध्यम पुरुष द्विवचने अपि थसि अपि रूपं तदेव भविष्यति दुग्धः। तसि थसि च एकं रूपं। कस्मात् कारणात्? तसः अपि तकारस्य धकारः, थसः अपि थकारस्य धकारः। बहुवचने थ प्रत्यये दुग्ध। मध्यम पुरुषे त्रिषु वचनेषु रूपाणि जातानि धोक्षि दुग्धः दुग्ध। उत्तम पुरुषे त्रिषु वचनेषु तत्र हकारस्य घत्वा भावः यतो हि झल्परः नास्ति, पदान्तत्वम् अपि नास्ति।
अतः घत्वा भावे मिपि उपधायाः गुणो भवति, वसि मसि गुणनिषेधो भवति ङित्वात्। अतः रूपाणि भवन्ति दोह्मि दुहुवः दुहुमः। एवं च परस्मैपदे रूपाणि उक्तानि। एवमेव आत्मनेपदे अपि रूपाणि भवन्ति। आत्मनेपदे रूपाणि कानि भवन्ति? दुग्धे दुहाते दुहते धुक्षे। अत्र थासः से वर्तते, तत्र शकारः अस्ति, अतः हकारस्य घकारादेशे कृते एकाचो बशो भष इति सूत्रेण सकारे परे दकारस्य धकारादेशो भष भावेन भवति। पुनः घकारस्य चर्त्वे ककारे ककारात् परस्य से प्रत्ययावयव सकारस्य मूर्धन्यादेशे कषयोः योगे क्ष इति रूपे किं जातं रूपं धुक्षे। आत्मनेपदे सर्वे प्रत्ययाः ङितः सन्ति, अतः सर्वेषु प्रत्ययेषु गुणनिषेधो जायते। द्विवचने आथामि दुहाथे, बहुवचने ध्वमि धुग्ध्वे। अत्र ध्व शब्दे परे अपि भष भावो भवति, दकारस्य धकारः, तेन रूपं भवति धुग्ध्वे। हकारस्य स्थाने घकारे, तदनन्तरम् एकाचो बशो भष इति सूत्रेण दकारस्य धकारे घकारस्य जस्त्वेन गकारे। उत्तम पुरुषे त्रिषु वचनेषु इतः एत्वे कृते दुहे, द्विवचने वहेः, बहुवचने महेश्च इकारस्य एत्वे दुहे दुहुवहे दुहुमहे इति रूपाणि भवन्ति। एवं च लटि लकारे आत्मनेपदे रूपाणि सन्ति दुग्धे दुहाते दुहते धुक्षे दुहाथे धुग्ध्वे दुहे दुहुवहे दुहुमहे। लिटि प्रक्रियायां कश्चन विशेषो नास्ति, सरलैव प्रक्रिया वर्तते। दु धातोः लिटि, लिटः स्थाने तिपि, तिपः स्थाने नलि, धातोर्द्वित्वे अभ्यासकार्ये दु दुः अ नलि परे उपधायाः उकारस्य गुणे दुदोह। दुदोह स गां यज्ञाय सस्याय मघवा दिवम। रघुवंशे कालिदासीये दुदोह लिटि लकारे परस्मैपदे प्रथम पुरुषैक वचने प्रयोगः। सः गां दुदोह। किमर्थं? यज्ञार्थं, यज्ञाय। मघवा, मघवा अपि दुदोह। मघवा कम दुदोह? दिवं दुदोह। मघवा दिवं दुदोह। राजा दिलीपः गां पृथिवीम्, अत्र गो शब्दः पृथिवीवाचकः, न केवलं धेनुवाचकः। गां पृथिवीं दुदोह। किमर्थं? यज्ञार्थं। मघवा इन्द्रः दिवं स्वर्गं दुदोह। किमर्थं? सस्यार्थं, वृष्टिद्वारा। दुदोह दुदुहतुः दुदुहुः दुदोहिथ दुदुहतुः दुदुह दुदोह दुदुहिव दुदुहिम। आत्मनेपदे दुदुहे दुदुहाते दुदुहिरे दुदुहिषे दुदुहाते दुदुहिड्वे दुदुहिद्वे विभाषेटः इति स्मरणीयम्। इणः हकारात् परः इट् वर्तते, अतः तस्मात् परस्य ढत्वं धकारस्य विकल्पेन भवति। उत्तम पुरुषे दुदुहे दुदुहि वहे दुदुहि महे। लुटि लकारेपि कश्चन विशेषो नास्ति। दोग्धा दोग्धारौ दोग्धारः दोग्धासि दोग्धास्थः दोग्धास्थः दोग्धास्मि दोग्धास्वः दोग्धास्मः। आत्मनेपदे दोग्धा दोग्धारौ दोग्धारः दोग्धासे दोग्धासाथे दोग्धाद्वे दोग्धाहे दोग्धास्वहे दोग्धास्महे। लिटि लकारे स्यो प्रत्ययावयव सकारे परतः घत्वानन्तरं भषभावो भविष्यति। दुह स्यति, स्य प्रत्यये परे धातोः उपधायाः गुणे दोह स्यति, तत्र हकारस्य धाधेर्धातुर्घ इति घत्वं दोघ स्यति, तदनन्तरम् एकाचो बशो भष
झषन्तस्य द्वोः सकारे परे दकारस्य भष्भावेन धकारः धोघस्यति धकारस्य चर्त्वे ककारः धोक्स्यति ककारात् परस्य स्यो प्रत्ययावयव सकारस्य षत्वं कषयोः योगे क्षकार रूपम तेन लृटि लकारे परस्मैपदे रूपाणि भवन्ति धोक्ष्यति धोक्ष्यतः धोक्ष्यन्ति धोक्ष्यसि धोक्ष्यथः धोक्ष्यथ धोक्ष्यामि धोक्ष्यावः धोक्ष्यामः आत्मनेपदे धोक्ष्यते धोक्ष्येते धोक्ष्यन्ते धोक्ष्यसे धोक्ष्येते धोक्ष्यत्वे धोक्ष्ये धोक्ष्यावहे धोक्ष्यामहे किम् अग्रे प्रवर्तनीयम् अथवा अत्रैव विरन्तव्यं का लोटः लकारस्य रूपाणि वक्तव्यानि भवतु उच्यन्ते रूपाणि लोटि लकारे परस्मैपदे यथा लट्वत् तथैव प्रक्रिया लटि रूपं भवति दोग्धि लोटि रूपं भवति इकारस्य उकारे कृते दोग्धु आशिषि अर्थे तु शब्दस्य स्थाने तातङ्गादेशे तातङ्गः ङित्वात् तत्र गुणो न भवति गुणो निषिध्यते किङिति च इति सूत्रेण तत्र रूपं भवति दुग्धात् दुग्धात् इति दुग्ध शब्दस्य पंचम्येकवचनम् इति न मन्तव्यम् अत्र लोटि तिङन्तम् इति पदं प्रथम पुरुषैकवचने अपि मध्यम पुरुषैकवचने अपि दोग्धु दुग्धात् द्विवचने तसः तामादेशे दुग्धां बहुवचने अन्ते हि इकारस्य उकारे दुहन्तु मध्यम पुरुषैकवचने मध्यम पुरुषैकवचने दुः सि इति वर्तते शपि शपो लुकि कृते किं रूपमस्ति दुः सि शेर् ह्यपि च इत्यनेन सेः स्थाने हि आदेशो भवति स हि अपित् वर्तते अपित्वात् ङिद्वत्वं भवति ङिद्वत्वात् गुणनिषेधो भवति यथा तिपि परे गुणः तथा शिपि परे गुणो नास्ति हौ आदेशे कृते तस्य ङित्वात् गुणनिषेधः तर्हि किं रूपं भवति दुः हि अग्रे प्रक्रिया हकारस्य किं दुः हि अस्ति हकारस्य घत्वं दादिर्धातोर्घः दुघ हि गकारान्तात् परस्य गकारात् परस्य वा हेः स्थाने धिः आदेशः विद्यादौ अर्थे आशिषितु धि आदेशं बाधित्वा तातङ्ग आदेशो भविष्यति दुग्धात् इति रूपं भविष्यति विद्यादौ अर्थे भूझल्भ्यो हेर्धिः घकारः झल् वर्तते झलन्तो धातुः अस्ति दुग्धातुः तस्मात् परस्य हेः स्थाने धिः आदेशो भवति धौ आदेशे कृते रूपं जातं दुग्धि घकारस्य जस्त्वे दुग्धि दुग्धि दुग्धात् दुग्धं दुग्धा उत्तम पुरुषे त्रिषु वचनेषु आडागमे आटः पित्वात् धातोः गुणो भवति रूपाणि भवन्ति दोहानि दोहाव दोहाम परस्मैपदे रूपाणि उक्तानि आत्मनेपदे यथा लटि लटि तथैव रूपाणि साधयित्वा आमेतः इति एकारस्य आमादेशो विधीयते रूपाणि भवन्ति दुग्धां दुहातां दुहतां मध्यम पुरुषैकवचने एकारस्य वकारादेशो भवति सभाभ्यां बाम्बौ रूपं भवति धुक्ष्व दुहातां धुग्ध्वं तत्र द्वे शब्दे एकारस्य अमादेशो भवति उत्तम पुरुषे आडागमे आटः पित्वात् धातोः उपधायाः गुणो भवति एत ऐ इति एकारस्य ऐकारादेशो भवति अतः रूपाणि भवन्ति दोहै दोहावहै दोहामहै एवं च लोटि लकारे अपि परस्मैपदे अपि आत्मनेपदे अपि रूपाणि उक्तानि अत्र ग्रन्थे किञ्चित् लिखितम् अस्ति लटि दोग्धि इति प्रथम पुरुषैकवचने
दुग्धः प्रथम पुरुष द्विवचने, धोक्षी मध्यम पुरुषैकवचने, दुग्धे आत्मनेपदे प्रथम पुरुषैकवचने, धुक्षे मध्यम पुरुषैकवचने, धुग्ध्वे मध्यम पुरुष बहुवचने, दोग्धु लोटी लकारे प्रथम पुरुषैकवचने, दुग्धि लोटी लकारे मध्यम पुरुषैकवचने, दोहानी लोटी लकारे उत्तम पुरुषैकवचने, धुक्ष्व आत्मनेपदे मध्यम पुरुषैकवचने। अग्रे किमस्ति? धुग्ध्वम लोटी लकारे आत्मनेपदे मध्यम पुरुष बहुवचने। कानिचन रूपाणि लिखितानि। अग्रे दोहै इत्यपि वर्तते आत्मनेपदे उत्तम पुरुषैकवचने। अस्माभिः सर्वाणि रूपाणि निगदितानि एव। भवतु अत्र पाठविरामः। ओम शान्तिः शान्तिः शान्तिः।